लोके देविष्टामुदारां तां पद्मने मे शरणमहं प्रपद्ये लक्ष्मी मे स्थान्तरुणे स्वाहा आदित्यवर्णे तपसोधे यातो वनस्पतिस्तव तस्य फलान्तपसानन्तमायान्तरायस्य भाक्ष्या लक्ष्मी स्वाहा वैद्यमान्देशकः कीर्तिस्तमन्नासः प्रादुर्भूतो सुराष्टेऽस्मिन् कीर्तिमधिसातु मे स्वाहा शुद्धिभाषा मलां ज्येष्ठामलक्ष्मीनाशयाम्यहम् अभूतमसमूर्धिञ्च सर्वानदि मे गृहा स्वाहा गन्धद्वारां दरादर्शां नित्यपुष्टाङ्गरेशनीम् ईश्वरीगुं सर्वभूतानान्तां विभोवक्वये श्रियं स्वाहा श्रीर्मे भजत लक्ष्मीर्मे सद स्वाहा मनसः कामाकोदिं वाचसत्यमसीमहि पशूनागुं रूपुन्नस्मै श्रीसैदांश स्वाहा कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रीं वासे मे कुले मातरं पद्मवारणीं स्वाहा स्निग्धानि क्लेदवसमे गृहे देवी मातरं श्रीं वासे मे कुले स्वाहा स्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं वामहे कविं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं वामहे कविं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं वामहे कविं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं वामहे कविं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं वामहे कविं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं वामहे कविं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं वामहे कविं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं वामहे कविं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं वामहे कविं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं वामहे कविं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा ओं गणानान्त्वा गणपतिं वामहे कविं कवीनापमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोदभिस्तेजादं स्वाहा श्रीमहागणाधिपतये सुपदये च नमः नीलग्रीवाशितिकण्ठाय नमः कवर्धने शिवयुक्तकेशाय नमः सहस्राक्षाय च चतुर्धन्वने नमो वैदिष्टमाजे सुमदे नमो प्रस्वाय च वामनाय नमो बृहदे च वर्षीयसे नमो अग्र्याय च प्रथमाय नमः आशवेश गिराय नमः शीघ्रियाय शीभ्याय नमः भूर्म्याय च अवस्वन्याय नमः स्तोदस्याय दीप्त्याय च नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय च प्रजाय नमो मध्यमाय च अल्भाय नमो जघन्याय च बुद्ध्याय नमः सौभ्याय हर्याय नमो याम्याय च क्षेम्याय च वर्याय च खल्याय नमः श्लोक्याय च अवसान्याय नमः वन्याय च कक्षाय नमस्वादिस्रवाय नमः आशेनाय च आशीर्वादाय नमः शूराय च अवभिन्ददे च नमो वर्मणे च वरोधने च नमो बिल्मने च कवचने च नमः सुदासु सेनाय च नमो दुन्दुभ्याय च अरण्याय च नमो दुष्टवे च पुरुषाय च नमो दूताय च प्रहीताय नमो शङ्करे च स्मृते च नमस्तेक्ष्णे च वैचायुधने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च रस्याय च नमो नाद्याय च वैशन्ताय च नमः कुप्याय च वच्याय च नमः वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः इध्रियाय च दप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च हरों हर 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 कालहर कष्टहर दुःखहर सर्वदारिद्र्य दुःखहर हरों हर हर नमः सोमाय च रुद्राय नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीशे च नमो वृक्षेभ्यः हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च उदराय च नमस्तीथ्याय च कूल्याय नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः तार्याय च आलाद्याय च नमः शिष्याय च भैन्याय च नमः सिगत्याय च पूर्वाक्षाय च नवरण्याय च प्रपथ्याय च नमः ककुंशलाय च क्षयनाय च नमः कवर्धने च प्लस्ते च नमो घोष्याय वृक्षाय च नमः स्थल्प्याय च गेक्षाय नमः काट्याय च कक्वरेष्ठाय च नमो दह्याय वेष्ट्याय नमः पाकुं सव्याय च रजस्याय च नमः शुष्क्याय च रीत्याय च नमो लोप्याय च लप्याय च नमः भूर्म्याय च सूर्म्याय च नमः पन्याय च पर्णशद्याय च नमो रुमानाय च अभिघ्नते च नमः